नम आभ्याधिनेभ्यो नमो नम आभ्याधिनेभ्यो विविध्यन्तेभ्य आभ्याधिनेभ्यो नमो नम आभ्याधिनेभ्यो विविध्यन्तेभ्यः आव्याधिनेभ्यो विविध्यन्तेभ्यो आव्याधिनेभ्यो विविध्यन्तेभ्यश्च च विविध्यन्तेभ्य आव्याधिनेभ्यो विविध्यन्तेभ्यश्च आव्याधिनेभ्य इत्याव्याधिनेभ्यः विविध्यन्तेभ्यश्च च विविध्यन्तेभ्यो विविध्यन्तेभ्यश्च वो वश्च विविध्यन्तेभ्यो विविध्यन्तेभ्यश्च वः विविध्यन्तेभ्य इति विविध्यन्तेभ्यः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नम उगणाभ्यो नमो नम उगणाभ्यस्त्रगुं हतेभ्य उगणाभ्यो नमो नम उगणाभ्यस्त्रगुं हतेभ्यः उगणाभ्यस्त्रगुं हतेभ्य उगणाभ्यस्त्रगुं हतेभ्यश्च चतुर्गुं हतेभ्य उगणाभ्यस्त्रगुं हतेभ्यश्च त्रिगुं हतेभ्यश्च त्रिगुं हतेभ्यस्त्रगुं हतेभ्यश्च वावश्च त्रिगुं हतेभ्यस्त्रगुं हतेभ्यश्च वः च वो वश्च च वो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो कृत्सेभ्यो नमो कृत्सेभ्यो कृत्सपदेभ्यो कृत्सेभ्यो नमो कृत्सेभ्यो कृत्सपदेभ्यः कृत्सेभ्यो कृत्सपदेभ्यश्च च कृत्सपदेभ्यो कृत्सपदेभ्यश्च कृत्सपदेभ्यश्च वो वश्च कृत्सपदेभ्यश्च वः कृत्सपदेभ्य इति कृत्सपदेभ्यः च वो वश्च च वो नमो वश्च च वो नमः वो नमो नमः नमो नमः नमो व्रातेभ्यो नमो व्रातेभ्यो व्रातपतेभ्यो नमो व्रातेभ्यो व्रातपतेभ्यः व्रातपदेभ्यश्च च व्रातपदेभ्यो व्रातपदेभ्यश्च व्रातपदेभ्यश्च वो वश्च व्रातपदेभ्यश्च वः व्रातपदेभ्य इति व्रातपदेभ्यः च वो वश्च च वो नमो वश्च च वो नमः वो नमो वो नमो नमः नमो गणेभ्यो नमो गणेभ्यो गणपतिभ्यो गणेभ्यो नमो गणेभ्यो गणपतिभ्यः गणेभ्यो गणपतिभ्यश्च च गणपतिभ्यो गणपतिभ्यश्च गणपतिभ्यश्च च गणपतिभ्यश्च वो वश्च गणपतिभ्यश्च वः गणपतिभ्य इति गणपतिभ्यः च
वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमो विरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च च विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च च विश्वरूपेभ्यो विश्वरूपेभ्यश्च वो वश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च वः विश्वरूपेभ्य इति विश्वरूपेभ्यः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमो महद्भ्यो महद्भ्यो नमो नमो महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो नमो नमो महद्भ्यः क्षुल्लकेभ्यः महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च च क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च महद्भ्य इति महत् क्षुल्लकेभ्यश्च च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च वो वश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च वः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमो रथेभ्यो रथेभ्यो नमो नमो रथेभ्यो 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 नमो नमो रथेभ्यो रथेभ्यः रथेभ्यो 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 रथेभ्यश्च च रथेभ्यो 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 रथेभ्यश्च रथेभ्य इति रथेभ्यः रथेभ्यश्च च रथेभ्यो रथेभ्यश्च वो वश्च रथेभ्यो रथेभ्यश्च वः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमो रथेभ्यो रथेभ्यो नमो नमो रथेभ्यो रथपतिभ्यो रथपतिभ्यो रथेभ्यो नमो नमो रथेभ्यो रथपतिभ्यः रथेभ्यो रथपतिभ्यो रथपतिभ्यो रथेभ्यो रथेभ्यो रथपतिभ्यश्च च रथपतिभ्यो रथेभ्यो रथेभ्यो रथपतिभ्यश्च रथपतिभ्यश्च रथपतिभ्यो रथपतिभ्यश्च वो वश्च रथपतिभ्यो रथपतिभ्यश्च वः रथपतिभ्य इति रथपतिभ्यः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यो नमो नमः सेनाभ्यः सेनानिभ्यः सेनानिभ्यः सेनाभ्यो नमो नमः सेनाभ्यः सेनानिभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यः सेनाभ्यः सेनाभ्यः सेनानिभ्यश्च च सेनानिभ्यः सेनाभ्यः सेनाभ्यः सेनानिभ्यश्च सेनानिभ्यश्च च सेनानिभ्यः सेनानिभ्यश्च वश्च सेनानिभ्यः सेनानिभ्यश्च वः सेनानिभ्य इति सेनानिभ्यः च वो वश्च च वो नमो नमो वश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमः शत्रुभ्यः शत्रुभ्यो नमो नमः शत्रुभ्यः संग्रहीतृभ्यः शत्रुभ्यो नमो नमः शत्रुभ्यः
सङ्ग्रहेतृभ्यः क्षत्रिभ्यः सङ्ग्रहेतृभ्यः सङ्ग्रहेतृभ्यः क्षत्रिभ्यः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्यः क्षत्रिभ्यः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च शत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च च सङ्ग्रहेतृभ्यः सङ्ग्रहेतृभ्यश्च वावश्च सङ्ग्रहेतृभ्यः सङ्ग्रहेतृभ्यश्च वः सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः च वावश्च च वो नमो नमोवश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमस्तक्षभ्यस्तक्षभ्यो नमो नमस्तक्षभ्यो रथकारेभ्यो नमो नमस्तक्षभ्यो रथकारेभ्यः तक्षभ्यो रथकारेभ्यो रथकारेभ्यस्तक्षभ्यस्तक्षभ्यो रथकारेभ्यश्च च रथकारेभ्यस्तक्षभ्यस्तक्षभ्यो रथकारेभ्यश्च तक्षभ्य इति तक्षभ्यः रथकारेभ्यश्च च रथकारेभ्यो रथकारेभ्यश्च वावश्च रथकारेभ्यो रथकारेभ्यश्च वः रथकारेभ्य इति रथकारेभ्यः च वावश्च च वो नमो नमोवश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमः कुलालेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यः कुलालेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यश्च च कर्मारेभ्यः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यश्च कर्मारेभ्यश्च च कर्मारेभ्यश्च वोवश्च कर्मारेभ्यश्च वः च वावश्च च वो नमो नमोवश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमः पुञ्जिष्टेभ्यो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यश्च च निषादेभ्यः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यश्च निषादेभ्यश्च च निषादेभ्यश्च वोवश्च निषादेभ्यश्च वः च भोवश्च च वो नमो नमोवश्च च भो नमः वो नमो नमो वो नमो नमः नमो नमः नम इषुकृभ्यो नमो नम इषुकृभ्यो धन्वकृभ्यो इषुकृभ्यो नमो नम इषुकृभ्यो धन्वकृभ्यः इषुकृभ्यो धन्वकृभ्यो धन्वकृभ्य इषुकृभ्य इषुकृभ्यो धन्वकृभ्यश्च च धन्वकृभ्य इषुकृभ्यो धन्वकृभ्यश्च इषुकृभ्य इति इषुकृभ्यः धन्वकृभ्यश्च च धन्वकृभ्यो धन्वकृभ्यश्च वावश्च धन्वकृभ्यो धन्वकृभ्यश्च वः धन्वकृभ्य इति धन्वकृभ्यः च वावश्च च वो नमो नमोवश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमो मृगयुभ्यो नमो मृगयुभ्यश्वनिभ्यो नमो मृगयुभ्यश्वनिभ्यः मृगयभ्यः श्वानेभ्यः श्वानेभ्यो मृगयभ्यो मृगयभ्यः श्वानेभ्यश्च च श्वानेभ्यो मृगयभ्यो मृगयभ्यः श्वानेभ्यश्च मृगयुभ्य इति मृगयुभ्यः श्वानेभ्यश्च च श्वानेभ्यश्च वावश्च श्वानेभ्यश्च वः श्वनिभ्य इति श्वनिभ्यः च वावश्च च वो नमो नमोवश्च च वो नमः वो नमो नमो वो नमो नमः नमो नमः नमः
श्वभ्यो नमो नमः श्वपतेभ्यो नमो नमः श्वभ्यः श्वभ्य इति श्वभ्यः स्वपदेभ्यश्च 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 वः श्वपदेभ्य इति श्वपदेभ्यः च वो नमो नमोश्च च वो नमः वो नमो नमो वो नमो नमः नम इति नमः नमो भवाय नमो नमो भवाय च भवाय नमो नमो भवाय च भवाय च रुद्राय च भवाय च रुद्राय रुद्राय च नमो नमश्च रुद्राय च नमः नमो नमश्च नमः शर्वाय नमश्च नमः शर्वाय शर्वाय नमो नमः शर्वाय च शर्वाय नमो नमः शर्वाय च शर्वाय च पशुपतये च शर्वाय च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च नमो नमश्च पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च नमो नीलग्रीवाय नमश्च नमो नीलग्रीवाय नमो नीलग्रीवाय नमो नीलग्रीवाय च नीलग्रीवाय नमो नीलग्रीवाय च नीलग्रीवाय च नीलग्रीवाय च शितिकण्ठाय च नीलग्रीवाय च शितिकण्ठाय नीलग्रीवाय इति नीलग्रीवाय शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय च शितिकण्ठाय च नमो नमश्च शितिकण्ठाय च नमः शितिकण्ठायेति शितिकण्ठाय च नमो नमश्च च नमः कपर्दिने नमश्च च नमः कपर्दिने नमः कपर्दिने नमो नमः कपर्दिने च कपर्दिने नमो नमः कपर्दिने च कपर्दिने च व्युक्तकेशाय च कपर्दिने च व्युक्तकेशाय व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय च व्युक्तकेशाय च नमो नमः च व्युक्तकेशाय च नमः व्युक्तकेशायेति व्युक्तकेशाय च नमो नमश्च च नमः सहस्राक्षाय नमश्च च नमः सहस्राक्षाय नमः सहस्राक्षाय नमो नमः सहस्राक्षाय च सहस्राक्षाय नमो नमः सहस्राक्षाय च सहस्राक्षाय च शतधन्वने च सहस्राक्षाय च शतधन्वने सहस्राक्षायेति सहस्रम् अक्षाय च शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने च शतधन्वने च नमो नमश्च शतधन्वने च नमः शतधन्वन इति शतधन्वने च नमो नमश्च नमो गिरिशाय नमश्च नमो गिरिशाय नमो गिरिशाय नमो गिरिशाय च गिरिशाय नमो गिरिशाय च गिरिशाय च गिरिशाय च विविष्टाय च गिरिशाय च विविष्टाय च शिविष्टाय च शिविष्टाय च शिविष्टाय च शिविष्टाय च शिविष्टाय च नमो नमश्च शिविष्टाय च नमः शिविष्टायेति शिविष्टाय च नमो नमश्च नमो मीडुष्टमाय
नमश्च च नमो मेरुष्टमाय नमो मेरुष्टमाय मेरुष्टमाय नमो नमो मेरुष्टमाय च मेरुष्टमाय नमो नमो मेरुष्टमाय च मेरुष्टमाय च मेरुष्टमाय मेरुष्टमाय चेषुमत इषुमते च मेरुष्टमाय मेरुष्टमाय चेषुमते मेरुष्टमायेति मेरुष्टमाय चेषुमत इषुमते च चेषुमते च चेषुमते च चेषुमते च इषुमते च चेषुमत इषुमते च नमो नमश्चेषुमत इषुमते च नमः इषुमत इतिषु मते च नमो नमश्च च नमः ह्रस्वाय ह्रस्वाय नमश्च च नमः ह्रस्वाय नमो ह्रस्वाय ह्रस्वाय नमो नमो ह्रस्वाय च ह्रस्वाय नमो नमो ह्रस्वाय च ह्रस्वाय च ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च ह्रस्वाय ह्रस्वाय च वामनाय च वामनाय वामनाय च वामनाय च वामनाय च वामनाय च वामनाय च वामनाय वामनाय च नमो नमश्च वामनाय वामनाय च नमः च नमो नमश्च च नमो बृहते बृहते नमश्च च नमो बृहते नमो बृहते बृहते नमो नमो बृहते च बृहते नमो नमो बृहते च बृहते च बृहते बृहते च वर्षीयसे वर्षीयसे च बृहते बृहते च वर्षीयसे च वर्षीयसे वर्षीयसे च वर्षीयसे च वर्षीयसे च वर्षीयसे च वर्षीयसे च वर्षीयसे वर्षीयसे च नमो नमश्च वर्षीयसे वर्षीयसे च नमः च नमो नमश्च च नमो वृद्धाय वृद्धाय नमश्च च नमो वृद्धाय नमो वृद्धाय वृद्धाय नमो नमो वृद्धाय च वृद्धाय नमो नमो वृद्धाय च वृद्धाय च वृद्धाय वृद्धाय च संवृध्वने संवृध्वने च वृद्धाय वृद्धाय च संवृध्वने च संवृध्वने संवृध्वने च संवृध्वने च संवृध्वने च संवृध्वने च संवृध्वने च संवृध्वने संवृध्वने च नमो नमश्च संवृध्वने संवृध्वने च नमः संवृध्वने इति संवृध्वने च नमो नमश्च च नमो अग्र्याय अग्र्याय नमश्च च नमो अग्र्याय नमो अग्र्याय अग्र्याय नमो नमो अग्र्याय च चाग्र्याय नमो नमो अग्र्याय च अग्र्याय च चाग्र्याय अग्र्याय च प्रथमाय प्रथमाय चाग्र्याय अग्र्याय च प्रथमाय च प्रथमाय प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय प्रथमाय च नमो नमश्च प्रथमाय प्रथमाय च नमः च नमो नमश्च च नम आशव आशवे नमश्च च नम आशवे नम आशव आशवे नमो नम आशवे च चाशवे नमो नम आशवे च आशवे च चाशव आशवे चाजिराय जिराय चाशव आशवे चाजिराय राजिराय जिराय च चाजिराय च चाजिराय च चाजिराय च अजिराय च चाजिराय जिराय च नमो नमश्चाजिराय जिराय च नमः च नमो नमश्च च नमः शीघ्रियाय शीघ्रियाय नमश्च च नमः शीघ्रियाय नमः शीघ्रियाय शीघ्रियाय नमो नमः शीघ्रियाय च शीघ्रियाय नमो नमः शीघ्रियाय च शीघ्रियाय च शीघ्रियाय शीघ्रियाय च शेभ्याय शेभ्याय च शीघ्रियाय शीघ्रियाय च शेभ्याय च शीभ्याय शीभ्याय च शीभ्याय च शीभ्याय च शीभ्याय च शेभ्याय च शेभ्याय शेभ्याय च नमो नमश्च शेभ्याय शेभ्याय च नमः च नमो नमश्च च नमः ऊर्म्याय नमश्च च नमः ऊर्म्याय नम ऊर्म्याय नमो नम ऊर्म्याय च चोर्म्याय नमो नम ऊर्म्याय च ऊर्म्याय च चोर्म्याय च वस्वन्याय वस्वन्याय चोर्म्याय च वस्वन्याय चावस्वन्याय वस्वन्याय च चावस्वन्याय च चावस्वन्याय च चावस्वन्याय च अवस्वन्याय च चावस्वन्याय वस्वन्याय च नमो नमश्चावस्वन्याय वस्वन्याय च नमः
अवस्वन्यायेत्यव स्वन्याय च नमो नमश्च च नमः स्रोतस्याय स्रोतस्याय नमश्च च नमः स्रोतस्याय नमः स्रोतस्याय स्रोतस्याय नमो नमः स्रोतस्याय च स्रोतस्याय नमो नमः स्रोतस्याय च स्रोतस्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय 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 च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय द्वीप्याय च चेति च नमो ज्येष्ठाय च ज्येष्ठाय नमो नमो ज्येष्ठाय च ज्येष्ठाय नमो नमो ज्येष्ठाय च ज्येष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय च कनिष्ठाय कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय कनिष्ठाय च नमो नमः च कनिष्ठाय कनिष्ठाय च नमः च नमो नमश्च च नमः पूर्वजाय पूर्वजाय नमश्च च नमः पूर्वजाय नमः पूर्वजाय पूर्वजाय नमो नमः पूर्वजाय च पूर्वजाय नमो नमः पूर्वजाय च पूर्वजाय च पूर्वजाय पूर्वजाय च परजाय परजाय च पूर्वजाय पूर्वजाय च परजाय पूर्वजायेति पूर्वजाय परजाय परजाय च परजाय च परजाय च परजाय च अपरजाय च परजाय परजाय च नमो नमः च परजाय परजाय च नमः अपरजाये च परजाय च नमो नमः च नमो मध्यमाय मध्यमाय नमः च नमो मध्यमाय नमो मध्यमाय मध्यमाय नमो नमो मध्यमाय च मध्यमाय नमो नमो मध्यमाय च मध्यमाय च मध्यमाय मध्यमाय चापकल्भाय पकल्भाय च मध्यमाय मध्यमाय चापकल्भाय चापकल्भाय पकल्भाय च चापकल्भाय च चापकल्भाय च चापकल्भाय च अपकल्भाय च चापकल्भाय पकल्भाय च नमो नमः चापकल्भाय पकल्भाय च नमः अपकल्भाय च गल्भाय च नमो नमः च नमो जघन्याय जघन्याय नमः च नमो जघन्याय नमो जगन्याय जगन्याय नमो नमो जगन्याय च जगन्याय नमो नमो जगन्याय च जघन्याय च जघन्याय जघन्याय च बुध्नियाय बुध्नियाय च जघन्याय जघन्याय च बुध्नियाय बुद्धियाय बुद्धियाय च बुद्धियाय च बुद्धियाय च बुद्धियाय च बुध्नियाय च बुध्नियाय बुध्नियाय नमो नमः च बुध्नियाय बुध्नियाय च नमः च नमो नमः च नमः सोभ्याय सोभ्याय नमः च नमः सोभ्याय नमः सोभ्याय सोभ्याय नमो नमः सोभ्याय च सोभ्याय नमो नमः सोभ्याय च सोभ्याय च सोभ्याय सोभ्याय च प्रतिसर्याय प्रतिसर्याय च सोभ्याय सोभ्याय च प्रतिसर्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय प्रतिसर्याय च नमो नमः च प्रतिसर्याय प्रतिसर्याय च नमः प्रतिसर्यायेति प्रतिसर्याय च नमो नमः च नमो यां याय नमश्च च नमो यां याय नमो यां याय नमो नमो यां याय च यां याय नमो नमो यां याय च यां याय च यां याय च क्षेम्याय क्षेम्याय च यां याय च क्षेम्याय चक्षेम्याय क्षेम्याय च चक्षेम्याय च चक्षेम्याय च चक्षेम्याय च क्षेम्याय च क्षेम्याय क्षेम्याय च नमो नमः च क्षेम्याय क्षेम्याय च नमः च नमो नमः च नम उर्वर्योर्वर्याय नमः च नम उर्वर्याय नमः उर्वर्याय नमो नमः उर्वर्याय च चोर्वर्याय नमो नमः उर्वर्याय च उर्वर्याय च चोर्वर्यायोर्वर्याय च खल्याय खल्याय चोर्वर्यायोर्वर्याय च खल्याय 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 च खल्याय च
खल्याय च खल्याय च नमो नमः च खल्याय च नमः नमो नमश्च नमः श्लोक्याय नमश्च नमः श्लोक्याय नमः श्लोक्याय नमो नमः श्लोक्याय च श्लोक्याय नमो नमः श्लोक्याय च श्लोक्याय च अवसान्याय च श्लोक्याय च अवसान्याय चावसान्याय च चावसान्याय च चावसान्याय च चावसान्याय च अवसान्याय च नमो नमश्चावसान्याय च नमः अवसान्यायेत्यवसान्याय च नमो नमश्च च नमो वन्याय नमश्च च नमो वन्याय नमो वन्याय नमो वन्याय च वन्याय नमो वन्याय च वन्याय च वन्याय च कक्षाय च वन्याय च कक्षाय कक्षाय च कक्षाय च कक्षाय च नमो नमश्च कक्षाय च नमः नमो नमः च नमः श्रवाय नमश्च च नमः श्रवाय नमः श्रवाय नमो नमः श्रवाय च श्रवाय नमो नमः श्रवाय च श्रवाय च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय प्रतिश्रवाय च नमो नमश्च प्रतिश्रवाय च नमः प्रतिश्रवाय च नमो नमश्च च नम आशुषेणाय नमश्च च नम आशुषेणाय नम आशुषेणाय नमो नम आशुषेणाय च चाशुषेणाय नमो नम आशुषेणाय च आशुषेणाय च चाशुषेणाय चाशुरथाय चाशुषेणाय चाशुरथाय आशुषेणाय चाशुषेणाय चाशुरथाय च चाशुरथाय च चाशुरथाय च चाशुरथाय च आशुरथाय च चाशुरथाय च नमो नमः चाशुरथाय च नमः आशुरथायेत्याशुरथाय च नमो नमश्च च नमः शूराय नमश्च च नमः शूराय नमः शूराय नमो नमः शूराय च शूराय नमो नमः शूराय च शूराय च विन्दते च शूराय चावभिन्दते च चावभिन्दते च चावभिन्दते च चावभिन्दते च अवविन्दते च चावविन्दते च नमो नमश्चावविन्दते च नमः अवभिन्दत इत्यवभिन्दते च नमो नमश्च च नमो वर्मिणे नमश्च च नमो वर्मिणे नमो वर्मिणे नमो वर्मिणे च वर्मिणे नमो वर्मिणे च वर्मिणे च वर्मिणे च वरुधिने च वर्मिणे च वरुधिने च वरोधिने च वरोधिने च वरोधिने च वरोधिने च वरुधिने च नमो नमश्च वरुधिने च नमः च नमो नमश्च च नमो भिल्मिने नमश्च च नमो भिल्मिने नमो भिल्मिने नमो भिल्मिने च भिल्मिने नमो भिल्मिने च भिल्मिने च कवचिने च भिल्मिने च कवचिने कवचिने च कवचिने च नमो नमश्च कवचिने च नमः च नमो नमश्च च नमः श्रुताय नमश्च च नमः श्रुताय नमो नमः श्रुताय च श्रुताय नमो नमः श्रुताय च श्रुताय च श्रुताय च श्रुतसेनाय च
श्रुताय श्रुताय च श्रुतसेनाय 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 च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय श्रुतसेनाय च सेनाय च श्रुतसेनाय चेति च ॐ श्रीकण्ठेश्वरार्पणमस्तु हर हर नमः पार्वती पतये महादेव